नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केन्द्रीय वित्तालयः भारतीय रिसर्व बैंक सुवर्णस्य निर्यासविषये नियन्त्रणं कर्तुं निश्चिगाय। साधारणरीत्या धनार्थी स्वस्य धनस्य आवश्यकवेलायां स्वर्णं ऋणरूपेण निक्षिप्य धनं सम्पादयति। किन्तु नूतननियमम् अनुसृत्य धनार्थिनः वित्तशेषिः प्रत्यर्पणशेषिः व्यक्तिगतविवरणानि च ससूक्ष्मं चिन्तनीयमिति केन्द्रवित्तालयः निर्दिशति। दुबाई अन्ताराष्ट्रविमानपत्तने सुवर्णनिलीयग्रहणावसरे प्रमुख कन्नड अभिनेत्री रक्षिपुरुषैः निगृहीता अस्ति। एतदर्थं सा बहुवारं सुवर्णवाहिकारूपेण बेङ्गळूरु विमानपत्ततः दुबाई देशं प्रति सञ्चरिता इति निर्णयः लब्धा च। अस्मिन् विषये बहु वैचित्र्यं किमिति चेत् अस्याः पिता कर्णाटकराष्ट्रे प्रमुख आरक्षितसेना नायकः भवतीति च। धन्यवादः।